सुपर्णस्तोत्रम्। देवावूचुः त्वं ऋषिस्त्वं महाभागः, त्वं देवः पतगेश्वरः, त्वं प्रभुस्तपनः सूर्यः, परमेष्टि प्रजापतिः, त्वमिन्द्रस्त्वं हयमुखः, त्वं सर्वस्त्वं जगत्पतिः, त्वं मुखं पद्मजो विप्रः, त्वमग्रिः पवनस्तथा, त्वं हि दाता विधाता च, त्वं विष्णुः सुरसत्तमः, त्वं महान् विभुः शाश्वतमृतं, त्वं महद्दशः, त्वं प्रभास्त्वमभिप्रेतं, त्वं नस्राणमनुत्तमं, त्वं गतिः सततं त्वत्तः कथं नः प्राप्नुयाद्भयं, बलोर्मिमान् साधुरदीनसत्त्वः, समृद्धिमान् दुर्विषहस्त्वमेव, त्वत्तः श्रुतं सर्वमहीनकीर्ते, ह्यनागतं चोपगतं च सर्वं, त्वमुत्तमः सर्वमिदं चराचरं, गभस्तिभिर्भानुरविवावभाससे, समाक्षिपन् भानुमतः प्रभां मुहुः, त्वमन्तकः सर्वमिदं ध्रुवाध्रुवं, दिवाकरः परिकृपितो यथा दहेत्, प्रजास्तथा दहसि हुताशनप्रभ, भयङ्करः प्रलय इवाग्निरुत्थितो, विनाशयन् युगपरिवर्तनान्तकृत्, खगेश्वरं शरणमुपागतां वयं, महोजसं ज्वलनसमानवर्चसं, तडित्प्रभं मितिमिरमभ्रगोचरं, महाबलं गरुडमुप्येतकेचरं, परावरं वरदमज्वव्यविक्रमं, तवोजसा सर्वमिदं प्रतापितं जगत्प्रभो तप्तसुवर्णवर्चसा, त्वं पाहि सर्वान् च सुरान् महात्मनः, भयान्विता नभसि विमानगामिनो, विमानिता विपतगतिं प्रयान्ति ते, ऋषेः सुतस्त्वमसि दयावतः प्रभो, महात्मनः खगवर कश्यपस्यः समाकृदः जगतो दयां परां, त्वमीशरः प्रशममुपैः पाहि नः, महाशनिस्फुरति समस्वनेन ते, दिशोम्बरं त्रिदिवमियं च मेदिनी, चलन्ति नः खग हृदयानि चानिशं, निगृह्यं तां वपुरिदमग्रिसन्निभं, तव द्युतिं कृपितकृतान्तसन्निभां, निशम्य नश्चलति मनोव्यस्थितम्, एवं स्तुतः सुपर्णस्तु देवैः सर्षिणगणैस्तदा, तेजः प्रतिसंहारमात्मनः स चकारः, इति श्रीमन्महाभारते आदिपर्वाणि सुपर्णस्तोत्रं सम्पूर्णम्।